बहुजन्म विपक्वेन सम्यग्योगसमाधिना द्रष्टुम् यतन्ते यतयः शून्यागारेषु यत्पदम् स एव भगवानद्य हेलनम् न गणय्यनः गृहेषु जातो ग्राम्याणाम् यस्वानाम् पक्षपोषणः स्वीयम् वाक्यम् वृतम् कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुः भगवान् ज्ञानम् भक्तानाम् मानवर्धनः तान्येव तेभिरूपाणि रूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानाम् अरूपिणः त्वाम् सूरिभिः तत्त्वबुभुत्सयाद्धाम् सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशोवबोध वीर्यश्रिया पूर्तमहम् प्रपद्ये परम् प्रदानम् पुरुषम् महान्तम् कालम् कविम् त्रिवृतम् लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चम् स्वच्छन्दशक्तिम् कपिलम् प्रपद्ये।